श्रीहनुमतस्तोत्र लाङ्गूलमृष्टवियदं बुधिमध्यमार्ग मुत्प्लुत्य यान्तममरेन्द्रमुदो निदानम् आस्फालितश्वकभुजस्फुटिताद्रिकाण्डम् द्राङ्मेथिलीनयननन्दनमद्य वन्दे मध्ये निशाचर महाभय दुर्विषह्यम् घोराद्भुतव्रतमियं यददश्चचार पत्ये तदस्य बहुधा परिणामदूतं सीतापुरस्कृततनुं हनुमन्तमीडे यः पादपङ्कजयुगं रघुनाथपल्या नैराश्यरूषितविरक्तमपि स्वरागः प्रागेव रागिविदधे बहुवन्दमानो वन्देञ्जनाजनुषमे शविशेषतुष्ट्यै तान् जानकी विरहवेदनहेतुभूतान् द्रागाकलय्य सदशोकवनीयवृक्षान् लङ्कालकानिव घनानुतपाटयदयस्तं हेमसुन्दरकपिं प्रणमामि पुष्ट्यै कोशाप्रतिध्वनितशैलगुहासहस्र सम्भान्तनादितवलन्मृगनाथयोथम् अक्षक्षयक्षणविलक्षितराक्षसेन्द्र मिन्द्रं कपीन्द्रपृतनावलयस्य वन्दे हेलाविलङ्घितमहार्णममप्यमन्दम् धूर्णद्गदा विहति वीक्ष्यतराक्षसेषु स्वं मोदवारिधिमपारमिवेक्ष्यमाणम् वन्देऽहमक्षयकुमारकमारकेशम् जम्भारिजित्पसफलम्भितपाशबन्धं ब्रह्मानुरोधमिव तत्क्षणमुद्वहन्तम् रौद्रावतारमपि रावणदीर्घदृष्टि सङ्कोचकारणमुदारहरिं भजामि दर्पोन्नमन्निशिचरेश्वरमूर्धचञ्चत् कोटिरचुम्बिनिजबिम्बमुदीक्ष्य हृष्टम् पश्यन्तमात्मभुजयन्त्रणपिष्यमाण तत्कायशोणितनिपातमपेक्षि वक्षः अक्षप्रभृत्यमरविक्रमवीरनाश क्रोधादिवद्रुतमुदञ्चितचन्द्रहासाम् निद्रापिताभ्रघनगर्जनघोरघोषैः संस्तम्भयन्तमभिनौमि दशास्य मूर्तिम् आशंस्यमानविजयं रघुनाथधाम शंसन्तमात्मकृतभूरिपराक्रमेण दौत्ये समागमसमन्वयमादिशन्तम् वन्दे हरिः क्षितिभृतः पृतनाप्रधानम् यस्योचितिं समुपदिष्टवतोऽधिपुच्छम् दम्भान्धितां धियमपेक्ष्य विवर्धमानः नक्तं चराधिपतिरोषहिरण्यरेता लङ्कां दिदक्षुरपतत्तमहं वृणोमि क्रन्दन्निशाचरकुलां ज्वलनावलीढेः साक्षात् गृहेरिव बहिः परिदेवमानां स्तब्धस्वपुच्छतटलग्नकपीटयोनि दन्दह्यमाननगरीं परिगाहमानां मूर्तेर्गृहासुभिरिवद्युपुरं व्रजद्भिर्योम्नीषणं परिगतं पतगैर्ज्वलब्धिः पीताम्बरं दधतमुच्छितदीप्तिपुच्छं सेनां वहद्विगहराजमिवाहमीडे स्तम्भीभवत्स्वगुरुबालधिवग्नवहनी ज्वालोल्ललद्दजपटामिव देवतुष्ट्यै वन्दे यथोपरि पुरो दिवि दर्शयन्तां मध्येव रामविजयाजिकवै जयन्तीम्
रक्षश्च ये कचित् कक्षकपुश्चितौ यः सीताशुचो निजविलोकनतो मृतायः दाहं व्यधादिव तदन्त्यविधेयभूतं लाङ्गूलदत्तदहनेन मुदेशनोऽस्तु आशुद्धये रघुपति प्रणयेकसाक्ष्ये वैदेहराजदुहितुः सरिदीश्वराय न्यासं ददानमिव पावकमापतन्तमब्धः प्रभञ्जनतनूजनुषं भजामि रक्षस्व तृप्तिरुडशान्तिविशेषशोण मक्षक्षयक्षणविधानमितात्मदाक्ष्यम् भास्वत प्रभात रविभानुभरावभासम् लंका भयं करममुं भगवन्तमीडे तीर्थो दधि जनकजार्पितमाप्यचूडा रत्नं रिपोरपि पुरं परमस्य दग्ध्वा श्रीराम हर्षगलदष्ट्वविसञ्च्यमानं तं ब्रह्मचारिवरवानरमाश्रयेऽहम् यः प्राणवायुजनितो गिरिशस्य शान्तः शिष्योऽपि गौतम गुरुर्मनुशङ्करात्मा हृद्यो हरस्य हरिवद्दरितां गतोऽपि धीधैर्यशास्त्रविभवे तुलमाश्रयेतं स्कन्धे दिवाह्य जगदुत्तरगीतिरीत्या यः पार्वतीश्वरमतोषयदाशुतोषं तस्मादवापचवारा न परानवाप्यां स्तं वानरं परमवैष्णवमीशमीडे उमापतिः कविपतिः स्तुतिर्बाल्यविजृम्भिता हनुमतस्तुष्टयेस्तु वीरविंशतिकाभिधा लाङ्गूलमृष्टवियदं बुधिमध्यमार्ग मुत्प्लुत्य यान्तममरेन्द्रमुदो निदानम् आस्फालितश्वकभुजस्फुटिताद्रिकाण्डं द्राङ्मेथिलीनयननन्दनमद्य वन्दे मध्ये निशाचरमहाभयदुर्विषह्यम् घोराद्भुतव्रतमियं यददश्चचार पत्ये तदस्य बहुधा परिणामदूतं सीतापुरस्कृततनुं हनुमन्तमीडे यः पादपङ्कजयुगं रघुनाथपल्या नैराश्यरूषितविरक्तमपि स्वरागः प्रागेव रागिविदधे बहुवन्दमानो वन्देञ्जनाजनुषमे शविशेषतुष्ट्यै तान् जानकी विरहवेदनहेतुभूतान् द्रागाकलय्य सदशोकवनीयवृक्षान् लङ्कालकानिव घनानुतपाटयदयस् तं हेमसुन्दरकपिं प्रणमामि पुष्ट्यै घोषप्रतिध्वनितशैलगुहासहस्र सम्भान्तनादितवलन्मृगनाथयोथम् अक्षक्षयक्षणविलक्षितराक्षसेन्द्र मिन्द्रं कपीन्द्रपृतनावलयस्य वन्दे हेलाविलङ्घितमहार्णमवाप्यमन्दं धूर्णद्गदा विहति वीक्ष्यत राक्षसेषु स्वं मोदवारिधिमपारमिवेक्ष्यमाणं वन्देऽहमक्षयकुमारकमारकेशम् जम्भारिजित्पसफलम्भितपाशबन्धं ब्रह्मानुरोधमिव तत्क्षणमुद्वहन्तम् रौद्रावतारमपि रावणदीर्घदृष्टि सङ्कोचकारणमुदारहरिं भजामि दर्पोन्नमन्निशिचरेश्वरमूर्धचञ्चत् कोटिरचुम्बिनिजबिम्बमुदीक्ष्य हृष्टम् पश्यन्तमात्मभुजयन्त्रणपिष्यमाण
तत्काय शोणितनिपातमपेक्षि वक्षः अक्ष प्रभृत्यमरविक्रम वीरनाश क्रोधादिवद्रुतमुदञ्चितचन्द्रहासाम् निद्रापिताभ्रघनगर्जन घोरघोषैः संस्तम्भयन्तमभिनौमि दशास्य मूर्तिम् आशंस्यमानविजयं रघुनाथ धाम शंसन्तमात्मकृतभूरिपराक्रमेण दौत्ये समागमसमन्वयमादिशन्तं वन्दे हरिः क्षितिभृतः पृतना प्रधानम् यस्योचितिं समुपदिष्टवतो दिपुच्छम् दम्भान्धितां धियमपेक्ष्य विवर्धमानः नक्तं चराधिपतिरोषहिरण्यरेता लङ्कां दिदक्षुरपतत्तमहं वृणोमि क्रन्दन्निशाचरकुलां ज्वलनावलीढेः साक्षात् गृहेरिव बहिः परिदेवमानां स्तब्धस्वपुच्छतटलग्नकपीटयोनि दन्दह्यमाननगरीं परिगाहमानां मूर्तेर्गृहासुभिरिवद्युपुरं व्रजद्भिर्योम्नीषणं परिगतं पतगैर्ज्वलब्धिः पीताम्बरं दधतमुच्छितदीप्तिपुच्छं सेनां वहद्विगहराजमिवाहमीडे स्तम्भीभवत्स्वगुरुबालधिवग्नवहनी ज्वालोल्ललद्दजपटामिव देवतुष्ट्यै वन्दे यथोपरि पुरो दिवि दर्शयन्तां मध्येव रामविजयाजिकवै जयन्तीं रक्षश्च एकचित्तकक्षकपुश्चितौ यः सीताशुचो निजविलोकनतो मृतायः दाहं व्यधादिव तदन्त्यविधेयभूतं लाङ्गूलदत्तदहनेन मुदे सनोऽस्तु आशुद्धये रघुपतिप्रणयैकसाक्ष्ये वैदेहराजदुहितुः सरिदीश्वराय न्यासं ददानमिव पावकमापतन्तं मब्धप्रभञ्जनतनूजनुषं भजामि रक्षस्व तृप्तिरुडशान्तिविशेषशोण मक्षक्षयक्षणविधानमितात्मदाक्ष्यं भास्वतप्रभातरविभानुभरावभासं लङ्काभयं करममुं भगवन्तमीडे तीर्थोदधि जनकजार्पितमाप्यचूडा रत्नं रिपोरपि पुरं परमस्य दग्ध्वा श्रीराम हर्षगलदश्वविषञ्च्यमानं तं ब्रह्मचारिवरवानरमाश्रयेऽहं यः प्राणवायुजनितो गिरिशस्य शान्तः शिष्योऽपि गौतमगुरुर्मनुशङ्करात्मा हृद्यो हरस्य हरिवद्दरितां गतोऽपि धीधैर्यशास्त्रविभवे तुलमाश्रयेतं स्कन्धे दिवाह्य जगदुत्तरगीतिरीत्या यः पार्वतीश्वरमतोषयदाशुतोषं तस्मादवापचवारा न परानवाप्यां स्तं वानरं परमवैष्णवमीशमीडे उमापतेः कविपतेः स्तुतिर्बाल्यविजृम्भिता हनुमतस्तुष्टयेस्तु वीरविंशतिकाभिधा लाङ्गूलमृष्टवियदं बुधिमध्यमार्ग मुत्प्लुत्य यान्तममरेन्द्रमुदो निदानम् आस्फालितश्वकभुजस्फुटिताद्रिकाण्डं द्राङ्मेथिलीनयननन्दनमद्य वन्दे मध्ये निशाचरमहाभयदुर्विषह्यं घोराद्भुतव्रतमियं यददश्चचार
पत्ये तदस्य बहुधा परिणामदूतं सीता पुरस्कृततनुं हनुमन्तमीडे यः पादपङ्कजयुगं रघुनाथपल्या नैराश्यरूषितविरक्तमपि स्वरागः प्रागेव रागिविदधे बहुवन्दमानो वन्देञ्जनाजनुषमेषविशेषतुष्ट्यै तान् जानकी विरहवेदनहेतुभूतान् द्रागाकलय्य सदशोकवनीय वृक्षान् लङ्कालकानिव घनानुतपाटयदयस्तं हेमसुन्दरकपिं प्रणमामि पुष्ट्यै कोशाप्रतिध्वनितशैलगुहासहस्र सम्भान्तनादितवलन्मृगनाथयोऽथ अक्षक्षयक्षणविलक्षितराक्षसेन्द्र मिन्द्रं कपीन्द्रपृतनावलयस्य वन्दे हेलाविलङ्घितमहार्णवमप्यमन्दं धूर्णद्गदा विहति वीक्ष्यतराक्षसेषु स्वं मोदवारिधिमपारमिवेक्ष्यमाणं वन्देऽहमक्षयकुमारकमारकेशम् जम्भारिजित्पसफलम्भितपाशबन्धं ब्रह्मानुरोधमिव तत्क्षणमुद्वहन्तं रौद्रावतारमपि रावणदीर्घदृष्टि सङ्कोचकारणमुदारहरिं भजामि दर्पोन्नमन्निशिचरेश्वरमूर्धचञ्चत् कोटीरचुम्बिनिजबिम्बमुदीक्ष्य हृष्टं पश्यन्तमात्मभुजयन्त्रणपिष्यमाण तत्कायशोणितनिपातमपेक्षि वक्षः अक्षप्रभृत्यमरविक्रमवीरनाश क्रोधादिवद्रुतमुदञ्चितचन्द्रहासाम् निद्रापिताभ्रघनगर्जनघोरघोषैः संस्तम्भयन्तमभिनौमि दशास्य मूर्तिम् आशंस्यमानविजयं रघुनाथधाम शंसन्तमात्मकृतभूरिपराक्रमेण दौत्ये समागमसमन्वयमादिशन्तं वन्दे हरिः क्षितिभृतः पृतना प्रधानं यस्योचितिं समुपदिष्टवतो दिपुच्छं दम्भान्धितां धियमपेक्ष्य विवर्धमानः नक्तं चराधिपतिरोषहिरण्यरेता लङ्कां दिदक्षुरपतत्तमहं वृणोमि क्रन्दन्निशाचरकुलां ज्वलनावलीढेः साक्षात् गृहेरिव बहिः परिदेवमानां स्तब्धस्वपुच्छतटलग्नकपीटयोनि दन्दह्यमाननगरीं परिगाहमानां मूर्तेर्गृहासुभिरिवद्युपुरं व्रजद्भिर्योम्नीषणं परिगतं पतगैर्ज्वलब्धिः पीताम्बरं दधतमुच्छितदीप्तिपुच्छं सेनां वहद्विगहराजमिवाहमीडे स्तम्भीभवत्स्वगुरुबालधिवग्नवहनी ज्वालोल्ललद्दजपटामिव देवतुष्ट्यै वन्दे यथोपरि पुरो दिवि दर्शयन्तां मध्येव रामविजयाजिकवै जयन्तीं रक्षश्च एकचित्तकक्षकपुश्चितौ यः सीताशुचो निजविलोकनतो मृतायः दाहं व्यधादिव तदन्त्यविधेयभूतं लाङ्गूलदत्तदहनेन मुदे सनोऽस्तु आशुद्धये रघुपतिप्रणयैकसाक्ष्ये वैदेहराजदुहितुः सरिदीश्वराय न्यासं ददानमिव पावकमापतन्तं
मब्ध प्रभञ्जन तनूजनुषं भजामि। रक्षस्व तृप्तिरुडशान्ति विशेषशोण मक्षक्षयक्षण विधानमितात्मदाक्ष्यम् भास्वत प्रभात रविभानुभरावभासं लंका भयं करममुं भगवन्तमीडे। तीर्थोदधि जनकजार्पितमाप्यचूडा रत्नं रिपोरपि पुरं परमस्य दग्ध्वा। श्रीराम हर्षगलदष्ट्वविषञ्चमानं तं ब्रह्मचारि वरवानरमाश्रयेऽहम्। यः प्राणवायुजनितो गिरिशस्य शान्तः शिष्योऽपि गौतम गुरुर्मनुशङ्करात्मा। हृद्यो हरस्य हरिवद्दरितां गतोऽपि धीधैर्यशास्त्रविभवे तुलमाश्रयेतम्। स्कन्धे दिवाह्य जगदुत्तरगीतिरीत्या यः पार्वतीश्वरमतोषयदाशुतोषम्। तस्मादवापचवारा न परानवाप्यां स्तं वानरं परमवैष्णवमीशमीडे। उमापतेः कविपतेः स्तुतिर्बाल्यविजृम्भिता हनुमतस्तुष्टयेस्तु वीरविंशतिकाभिधा। लाङ्गूलमृष्टवियदं बुधिमध्यमार्ग मुत्प्लुत्य यान्तममरेन्द्रमुदो निदानम्। आस्फालितश्वकभुजस्फुटिताद्रिकाण्डं द्राङ्मेथिलीनयननन्दनमद्य वन्दे। मध्ये निशाचरमहाभयदुर्विषह्यं घोराद्भुतव्रतमियं यददश्चचारम्। पत्ये तदस्य बहुधा परिणामदूतं सीतापुरस्कृततनुं हनुमन्तमीडे। यः पादपङ्कजयुगं रघुनाथपल्या नैराश्यरूषितविरक्तमपि स्वरागः। प्रागेव रागिविदधे बहुवन्दमानो वन्देञ्जनाजनुषमे सविशेषतुष्ट्यै। तान् जानकी विरहवेदनहेतुभूतान् द्रागाकलय्य सदशोकवनीयवृक्षान्। लङ्कालकानिव घनानुतपाटयदयस्तं हेमसुन्दरकपिं प्रणमामि पुष्ट्यै। घोषप्रतिध्वनितशैलगुहासहस्र सम्भान्तनादितवलन् मृगनाथयोथम्। अक्षक्षयक्षणविलक्षितराक्षसेन्द्र मिन्द्रं कपीन्द्रपृतनावलयस्य वन्दे। हेलाविलङ्घितमहार्णमवाप्यमन्दम् धूर्णाद्गदा विहति वीक्ष्यतराक्षसेषु। स्वं मोदवारिधिमपारमिवेक्ष्यमाणं वन्देऽहमक्षयकुमारकमारकेशम्। जम्भारिजित्पसफलम्भितपाशबन्धं ब्रह्मानुरोधमिव तत्क्षणमुद्वहन्तम्। रौद्रावतारमपि रावणदीर्घदृष्टि सङ्कोचकारणमुदारहरिं भजामि। दर्पोन्नमन्निशिचरेश्वरमूर्धचञ्चत् कोटिरचुम्बिनिजबिम्बमुदीक्ष्य हृष्टम्। पश्यन्तमात्मभुजयन्त्रणपिष्यमाण तत्कायशोणितनिपातमपेक्षि वक्षः। अक्षप्रभृत्यमरविक्रमवीरनाश क्रोधादिवद्रुतमुदञ्चितचन्द्रहासाम्। निद्रापिताभ्रघनगर्जनघोरघोषैः संस्तम्भयन्तमभिनौमि दशास्य मूर्तिम्। आशंस्यमानविजयं रघुनाथधाम शंसन्तमात्मकृतभूरिपराक्रमेण।
दौत्ये समागमसमन्वयमादिशन्तं वन्दे हरिः क्षितिभृतः पृतना प्रधानम् यस्योचितिं समुपदिष्टवतो दिपुच्छम् दम्भान्धितां धियमपेक्ष्य विवर्धमानः नक्तं चराधिपतिरोषहिरण्यरेता लङ्कां दिदक्षुरपतत्तमहं वृणोमि क्रन्दन्निशाचरकुलां ज्वलनावलीढेः साक्षात् गृहेरिव बहिः परिदेवमानां स्तब्धस्वपुच्छतटलग्नकपीटयोनि दन्दह्यमाननगरीं परिगाहमानां मूर्तेर्गृहासुभिरिवद्युपुरं व्रजद्भिर्योम्नीषणं परिगतं पतगैर्ज्वलब्धिः पीताम्बरं दधतमुच्छितदीप्तिपुच्छं सेनां वहद्विगहराजमिवाहमीडे स्तम्भीभवत्स्वगुरुबालधिवग्नवहनी ज्वालोल्ललद्दजपटामिव देवतुष्ट्यै वन्दे यथोपरि पुरो दिवि दर्शयन्तां मध्येव रामविजयाजिकवैजयन्तीं रक्षश्च ये कचित्कक्षकपुश्चितौ यः सीताशुचो निजविलोकनतो मृतायः दाहं व्यधादिव तदन्त्यविधेयभूतं लाङ्गूलदत्तदहनेन मुदे सनोऽस्तु आशुद्धये रघुपतिप्रणयैकसाक्ष्ये वैदेहराजदुहितुः सरिदीश्वराय न्यासं ददानमिव पावकमापतन्तं मब्धप्रभञ्जनतनूजनुषं भजामि रक्षस्व तृप्तिरुडशान्तिविशेषशोण मक्षक्षयक्षणविधानमितात्मदाक्षं भास्वतप्रभातरविभानुभरावभासं लङ्काभयं करममुं भगवन्तमीडे तीर्थोदधि जनकजार्पितमाप्यचूडा रत्नं रिपोरपि पुरं परमस्य दग्ध्वा श्रीराम हर्षगलदष्ट्वविषञ्चमानं तं ब्रह्मचारिवरवानरमाश्रयेऽहम् यः प्राणवायुजनितो गिरिशस्य शान्तः शिष्योऽपि गौतमगुरुर्मनुशङ्करात्मा हृद्यो हरस्य हरिवद्दरितां गतोऽपि धीधैर्यशास्त्रविभवे तुलमाश्रयेतं स्कन्धे दिवाह्य जगदुत्तरगीतिरीत्या यः पार्वतीश्वरमतोषयदाशुतोषं तस्मादवापचवारा न परानवाप्यां स्तं वानरं परमवैष्णवमीशमीडे उमापतिः कविपतिः स्तुतिर्बाल्यविजृम्भिता हनुमतस्तुष्टयेस्तु वीरविंशतिकाभिधा लाङ्गूलमृष्टवियदं बुधिमध्यमार्ग मुत्प्लुत्य यान्तममरेन्द्रमुदो निदानम् आस्फालितश्वकभुजस्फुटिताद्रिकाण्डं द्राङ्मेथिलीनयननन्दनमद्य वन्दे मध्ये निशाचरमहाभयदुर्विषह्यम् घोराद्भुतव्रतमियं यददश्चचार पत्ये तदस्य बहुधा परिणामदूतं सीतापुरस्कृततनुं हनुमन्तमीडे यः पादपङ्कजयुगं रघुनाथपल्या नैराश्यरूषितविरक्तमपि स्वरागः प्रागेव रागिविदधे बहुवन्दमानो वन्देञ्जनाजनुषमे शविशेषतुष्ट्यै तान् जानकी विरहवेदनहेतुभूतान्
द्रागाकलय्य सदशोकवनीय वृक्षान् लङ्कालकानिव घनानुतपाटयदयस्तं हेमसुन्दरकपिं प्रणमामि पुष्ट्यै कोशाप्रतिध्वनितशैलगुहासहस्र सम्भान्तनादितवलन्मृगनाथयोऽथ अक्षक्षयक्षणविलक्षितराक्षसेन्द्र मिन्द्रं कपीन्द्रपृतनावलयस्य वन्दे हेलाविलङ्घितमहार्णममप्यमन्दम् धूर्णद्गदा विहति वीक्ष्यतराक्षसेषु स्वं मोदवारिधिमपारमिवेक्ष्यमाणं वन्देऽहमक्षयकुमारकमारकेशम् जम्भारिजित्पसफलम्भितपाशबन्धं ब्रह्मानुरोधमिव तत्क्षणमुद्वहन्तम् रौद्रावतारमपि रावणदीर्घदृष्टि सङ्कोचकारणमुदारहरिं भजामि दर्पोन्नमन्निशिचरेश्वरमूर्धचञ्चत् कोटिरचुम्बिनिजबिम्बमुदीक्ष्य हृष्टं पश्यन्तमात्मभुजयन्त्रणपिष्यमाण तत्कायशोणितनिपातमपेक्षि वक्षः अक्षप्रभृत्यमरविक्रमवीरनाश क्रोधादिवद्रुतमुदञ्चितचन्द्रहासाम् निद्रापिताभ्रघनगर्जनघोरघोषैः संस्तम्भयन्तमभिनौमि दशास्य मूर्तिम् आशंस्यमानविजयं रघुनाथधाम शंसन्तमात्मकृतभूरिपराक्रमेण दौत्ये समागमसमन्वयमादिशन्तं वन्दे हरिः क्षितिभृतः पृतनाप्रधानम् यस्योचितिं समुपदिष्टवतो दिपुच्छम् दम्भान्धितां धियमपेक्ष्य विवर्धमानः नक्तं चराधिपतिरोषहिरण्यरेता लङ्कां दिधक्षुरपतत्तमहं वृणोमि क्रन्दन्निशाचरकुलां ज्वलनावलीढेः साक्षात् गृहेरिव बहिः परिदेवमानां स्तब्धस्वपुच्छतटलग्नकपीटयोनि दन्दह्यमाननगरीं परिगाहमानां मूर्तेर्गृहासुभिरिवद्युपुरं व्रजद्भिर्योम्नीषणं परिगतं पतगैर्ज्वलब्धिः पीताम्बरं दधतमुच्छितदीप्तिपुच्छं सेनां वहद्विगहराजमिवाहमीडे स्तम्भीभवत्स्वगुरुबालधिवग्नवहनी ज्वालोल्ललद्दजपटामिव देवतुष्ट्यै वन्दे यथोपरि पुरो दिवि दर्शयन्तां मध्येव रामविजयाजिकवैजयन्तीं रक्षश्च एकचित्तकक्षकपुश्चितौ यः सीताशुचो निजविलोकनतो मृतायः दाहं व्यधादिव तदन्त्यविधेयभूतं लाङ्गूलदत्तदहनेन मुदेशनोऽस्तु आशुद्धये रघुपतिप्रणयैकसाक्ष्ये वैदेहराजदुहितुः सरिदीश्वराय न्यासं ददानमिव पावकमापतन्तं मब्धप्रभञ्जनतनूजनुषं भजामि रक्षस्व तृप्तिरुडशान्तिविशेषशोण मक्षक्षयक्षणविधानमितात्मदाक्षं भास्वतप्रभातरविभानुभरावभासं लङ्काभयं करममुं भगवन्तमीडे तीर्थो दधि जनकजार्पितमाप्यचूडा रत्नं रिपोरपि पुरं परमस्य दग्ध्वा श्रीराम हर्षगलदश्वविसञ्च्यमानं
तं ब्रह्मचारिवरवानरमाश्रयेऽहं यः प्राणवायुजनितो गिरिशस्य शान्तः शिष्योऽपि गौतमगुरुर्मनुशङ्करात्मा हृद्यो हरस्य हरिवद्दरितां गतोऽपि धीधैर्यशास्त्रविभवे तुलमाश्रयेतं स्कन्धे दिवाह्य जगदुत्तरगीतिरीत्या यः पार्वतीश्वरमतोषयदाशुतोषं तस्मादवापचवारा न परानवाप्यां स्तं वानरं परमवैष्णवमीशमीडे उमापतेः कविपतेः स्तुतिर्बाल्यविजृम्भिता हनुमतस्तुष्टयेस्तु वीरविंशतिकाभिधा लाङ्गूलमृष्टवियदं बुधिमध्यमार्ग मुत्प्लुत्य यान्तममरेन्द्रमुदो निदानम् आस्फालितश्वकभुजस्फुटिताद्रिकाण्डं द्राङ्मेथिलीनयननन्दनमद्य वन्दे मध्ये निशाचरमहाभयदुर्विषह्यं घोराद्भुतव्रतमियं यददश्चचार पत्ये तदस्य बहुधा परिणामदूतं सीता पुरस्कृततनुं हनुमन्तमीडे यः पादपङ्कजयुगं रघुनाथपल्या नैराश्यरूषितविरक्तमपि स्वरागः प्रागेव रागिविदधे बहुवन्दमानो वन्देञ्जनाजनुषमे शविशेषतुष्ट्यै तान् जानकी विरहवेदनहेतुभूतान् द्रागाकलय्य सदशोकवनीयवृक्षान् लङ्कालकानिव घनानुतपाटयदयस्तं हेमसुन्दरकपिं प्रणमामि पुष्ट्यै कोशाप्रतिध्वनितशैलगुहासहस्र सम्भान्तनादितवलन्मृगनाथयोथम् अक्षक्षयक्षणविलक्षितराक्षसेन्द्र मिन्द्रं कपीन्द्रपृतनावलयस्य वन्दे हेलाविलङ्घितमहार्णमवाप्यमन्दं धूर्णद्गदाविहति वीक्ष्यतराक्षसेषु स्वं मोदवारिधिमपारमिवेक्ष्यमाणं वन्देऽहमक्षयकुमारकमारकेशं जम्भारिजित्पसफलम्भितपाशबन्धं ब्रह्मानुरोधमिव तत्क्षणमुद्वहन्तं रौद्रावतारमपि रावणदीर्घदृष्टि सङ्कोचकारणमुदारहरिं भजामि दर्पोन्नमन्निशिचरेश्वरमूर्धचञ्चत् कोटिरचुम्बिनिजबिम्बमुदीक्ष्य हृष्टं पश्यन्तमात्मभुजयन्त्रणपिष्यमाण तत्कायशोणितनिपातमपेक्षि वक्षः अक्षप्रभृत्यमरविक्रमवीरनाश क्रोधादिवद्रुतमुदञ्चितचन्द्रहासां निद्रापिताभ्रघनगर्जनघोरघोषैः संस्तम्भयन्तमभिनौमि दशास्य मूर्तिम् आशंस्यमानविजयं रघुनाथधाम शंसन्तमात्मकृतभूरिपराक्रमेण दौत्ये समागमसमन्वयमादिशन्तं वन्दे हरिः क्षितिभृतः पृतनाप्रधानम् यस्योचितिं समुपदिष्टवतोऽधिपुच्छं दम्भान्धितां धियमपेक्ष्य विवर्धमानः नक्तं चराधिपतिरोषहिरण्यरेता लङ्कां दिदक्षुरपतत्तमहं वृणोमि क्रन्दन्निशाचरकुलां ज्वलनावलीढेः साक्षात् गृहेरिव बहिः परिदेवमानां
स्तब्धस्वपुच्छतटलग्नकपीटयोनि दन्दह्यमाननगरीं परिगाहमानां मूर्तेर्गृहासुभिरिवद्युपुरं व्रजद्भिर्योम्नीषणं परिगतं पतगैर्ज्वलब्धिः पीताम्बरं दधतमुच्छितदीप्तिपुच्छं सेनां वहद्विगहराजमिवाहमीडे स्तम्भीभवत्स्वगुरुबालधिवग्नवहनी ज्वालोल्ललद्दजपटामिव देवतुष्ट्यै वन्दे यथोपरि पुरो दिवि दर्शयन्तां मध्येव रामविजयाजिकवैजयन्तीं रक्षश्च ये कचित्कक्षकपुश्चितौ यः सीताशुचो निजविलोकनतो मृतायः दाहं व्यधादिव तदन्त्यविधेयभूतं लाङ्गूलदत्तदहनेन मुदे सनोऽस्तु आशुद्धये रघुपतिप्रणयैकसाक्ष्ये वैदेहराजदुहितुः सरिदीश्वराय न्यासं ददानमिव पावकमापतन्तमब्धप्रभञ्जनतनूजनुषं भजामि रक्षस्व तृप्तिरुडशान्तिविशेषशोण मक्षक्षयक्षणविधानमितात्मदाक्षं भास्वतप्रभातरविभानुभरावभासं लङ्काभयं करममुं भगवन्तमीडे तीर्थोदधि जनकजार्पितमाप्यचूडा रत्नं रिपोरपि पुरं परमस्य दग्ध्वा श्रीराम हर्षगलदश्वविषञ्चमानं तं ब्रह्मचारिवरवानरमाश्रयेऽहं यः प्राणवायुजनितो गिरिशस्य शान्तः शिष्योऽपि गौतमगुरुर्मनुशङ्करात्मा हृद्यो हरस्य हरिवद्दरितां गतोऽपि धीधैर्यशास्त्रविभवे तुलमाश्रयेतं स्कन्धे दिवाह्य जगदुत्तरगीतिरीत्या यः पार्वतीश्वरमतोषयदाशुतोषं तस्मादवापचवारा न परानवाप्यां स्तं वानरं परमवैष्णवमीशमीडे उमापतेः कविपतेः स्तुतिर्बाल्यविजृम्भिता हनुमतस्तुष्टयेस्तु वीरविंशतिकाभिधा लाङ्गूलमृष्टवियदं बुधिमध्यमार्ग मुत्प्लुत्य यान्तममरेन्द्रमुदो निदानम् आस्फालितश्वकभुजस्फुटिताद्रिकाण्डं द्राङ्मेथिलीनयननन्दनमद्य वन्दे मध्ये निशाचरमहाभयदुर्विषह्यं घोराद्भुतव्रतमियं यददश्चचार पत्ये तदस्य बहुधा परिणामदूतं सीतापुरस्कृततनुं हनुमन्तमीडे यः पादपङ्कजयुगं रघुनाथपल्या नैराश्यरूषितविरक्तमपि स्वरागैः प्रागेव रागिविदधे बहुवन्दमानो वन्देञ्जनाजनुषमे शविशेषतुष्ट्यै तान् जानकी विरहवेदनहेतुभूतान् द्रागाकलय्य सदशोकवनीयवृक्षान् लङ्कालकानिव घनानुतपाटयदयस्तं हेमसुन्दरकपिं प्रणमामि पुष्ट्यै कोशाप्रतिध्वनितशैलगुहासहस्र सम्भान्तनादितवलन्मृगनाथयोथम् अक्षक्षयक्षणविलक्षितराक्षसेन्द्र मिन्द्रं कपीन्द्रपृतनावलयस्य वन्दे हेलाविलङ्घितमहार्णवमप्यमन्दं
धूर्णद्गदा विहति वीक्ष्यत राक्षसेषु स्वं मोदवारिधिमपारमिवेक्ष्यमाणम् वन्देऽहमक्षयकुमारकमारकेशम् जम्भारिजित्पसफलम्भितपाशबन्धम् ब्रह्मानुरोधमिव तत्क्षणमुद्वहन्तम् रौद्रावतारमपि रावणदीर्घदृष्टि सङ्कोचकारणमुदारहरिं भजामि दर्पोन्नमन्निशिचरेश्वरमूर्धचञ्चत् कोटिरचुम्बिनिजबिम्बमुदीक्ष्य हृष्टम् पश्यन्तमात्मभुजयन्त्रणपिष्यमाण तत्कायशोणितनिपातमपेक्षि वक्षः अक्षप्रभृत्यमरविक्रमवीरनाश क्रोधादिवद्रुतमुदञ्चितचन्द्रहासाम् निद्रापिताभ्रघनगर्जनघोरघोषैः संस्तम्भयन्तमभिनौमि दशास्य मूर्तिम् आशंस्यमानविजयं रघुनाथधाम शंसन्तमात्मकृतभूरिपराक्रमेण दौत्ये समागमसमन्वयमादिशन्तं वन्दे हरिः क्षितिभृतः पृतना प्रधानम् यस्योचितिं समुपदिष्टवतोऽधिपुच्छम् दम्भान्धितां धियमपेक्ष्य विवर्धमानः नक्तं चराधिपतिरोषहिरण्यरेता लङ्कां दिदक्षुरपतत्तमहं वृणोमि क्रन्दन्निशाचरकुलां ज्वलनावलीढेः साक्षात् गृहेरिव बहिः परिदेवमानां स्तब्धस्वपुच्छतटलग्नकपीटयोनि दन्दह्यमाननगरीं परिगाहमानां मूर्तेर्गृहासुभिरिवद्युपुरं व्रजद्भिर्योम्नीषणं परिगतं पतगैर्ज्वलब्धिः पीताम्बरं दधतमुच्छितदीप्तिपुच्छम् सेनां वहद्विगहराजमिवाहमीडे स्तम्भीभवत्स्वगुरुबालधिवग्नवहनी ज्वालोल्ललद्दजपटामिव देवतुष्ट्यै वन्दे यथोपरि पुरो दिवि दर्शयन्तां मध्येव रामविजयाजिकवै जयन्तीम् रक्षश्च ये कचित्कक्षकपुश्चितौ यः सीताशुचो निजविलोकनतो मृतायः दाहं व्यधादिव तदन्त्यविधेयभूतं लाङ्गूलदत्तदहनेन मुदे सनोऽस्तु आशुद्धये रघुपतिप्रणयैकसाक्ष्ये वैदेहराजदुहितुः सरिदीश्वराय न्यासं ददानमिव पावकमापतन्तं मब्धप्रभञ्जनतनूजनुषं भजामि रक्षस्व तृप्तिरुडशान्तिविशेषशोण मक्षक्षयक्षणविधानमितात्मदाक्षम् भास्वतप्रभातरविभानुभरावभासम् लङ्काभयं करममुं भगवन्तमीडे तीर्थोदधि जनकजार्पितमाप्यचूडा रत्नं रिपोरपि पुरं परमस्य दग्ध्वा श्रीराम हर्षगलदष्ट्वविषञ्चमानं तं ब्रह्मचारिवरवानरमाश्रयेऽहम् यः प्राणवायुजनितो गिरिशस्य शान्तः शिष्योऽपि गौतमगुरुर्मनुशङ्करात्मा हृद्यो हरस्य हरिवद्दरितां गतोऽपि धीधैर्यशास्त्रविभवे तुलमाश्रयेतं स्कन्धे दिवाह्य जगदुत्तरगीतिरीत्या यः पार्वतीश्वरमतोषयदाशुतोषं तस्मादवापचवारा न परानवाप्यां
स्तं वानरं परमवैष्णवमीशमीडे उमापतेः कविपतेः स्तुतिर्बाल्यविजम्भिता हनुमतस्तुष्टयेस्तु वीरविंशतिकाभिधा